इदानीं भाषासङ्गम कार्यक्रमे अद्य संस्कृतस्य पर्यायः अतः इदानीं पञ्च संस्कृतवाक्यानाम् अभ्यासं कुर्मः हलो नमो नमः नमो नमः व्हाट इज योर नेम व्हाट इज योर नेम लड़कों के लिए है भवतः नाम किम् भवतः नाम किम् लड़कियां हो तो भवत्याः नाम किम् भवत्याः नाम किम् माय नेम इज लक्ष्मी माय नेम इज लक्ष्मी मम नाम लक्ष्मी अस्ति मम नाम लक्ष्मी अस्ति हाउ आर यू हाउ आर यू लड़कों के लिए भवान कथम अस्ति भवान कथम अस्ति लड़कियों के लिए भवती कथम अस्ति भवती कथम अस्ति आई एम फाइन आई एम फाइन अहम कुशली अहम कुशली लड़कियां कहेंगे अहम कुशलिनी अस्मि अहम कुशलिनी अस्मि पुनरेकवारम नमो नमः नमो नमः भवतः नाम किम् भवतः नाम किम् भवत्याः नाम किम् भवत्याः नाम किम् मम नाम स्वीय नाम उच्चारणं कुर्वन्तु मम नाम भवान् अथवा भवती भवती कथम् अस्ति भवती कथम् अस्ति भवान् कथम् अस्ति भवान् कथम् अस्ति अहं कुशली अस्मि अहं कुशली अस्मि अहं कुशलिनी अस्मि अहं कुशलिनी अस्मि